जानकीकान्तस्मरणं जय जय राम राम। श्री सीता लक्ष्मण भरत शत्रुघ्न हनुमत् समेत श्रीरामचन्द्र परब्रह्मणे नमः। सर्गः 5 श्लोका नंबर 1। अथ पंचमः सर्गः। ततः समध्यङ्गतमंशुमन्तं ज्योत्स्नावितानं मुहुरुद्वमन्तं ददर्श धीमान् भुवि भानुमन्तं गोष्ठे वृषं मत्तमिव भ्रमन्तं लोकस्य पापानि विनाशयन्तं महोदधिं चापि समेधयन्तं भूतानि सर्वाणि विराजयन्तं ददर्श शीतांशुमथाभियान्तम् या भाति लक्ष्मीर्भुवि मन्दरस्था यथा प्रदोषेषु च सागरस्था तथैव तोयेषु च पुष्करस्था रराजसा चारुनिशाकरस्था हंसो यथा राजतपञ्जरस्थः सिंहो यथा मन्दरकन्दरस्थः वीरो यथा गर्वितकुञ्जरस्थः चन्द्रोऽपि बभ्राज तथाम्बरस्थः स्थितः ककुद्मानिव तीक्ष्णशृङ्गः महाचलश्वेत इवोर्ध्वशृङ्गः हस्तीव जाम्बूनदबद्धशृङ्गः विभाति चन्द्रः परिपूर्णशृङ्गः विनष्टशीताम्बुतुषारपङ्कः महाग्रहग्राहविनष्टपङ्कः प्रकाशलक्ष्म्याश्रयनिर्मलाङ्कः रराजचन्द्रो भगवान् शशाङ्कः शिलातलं प्राप्य यथा मृगेन्द्रः महारणं प्राप्य यथा गजेन्द्रः राज्यं समासाद्य यथा नरेन्द्रः तथा प्रकाशो विरराजचन्द्रः प्रकाशचन्द्रोदयनष्टदोषः प्रवृद्धरक्षः पिशिताशदोषः रामाभिरामेरितचित्तदोषः स्वर्गप्रकाशो भगवान् प्रदोषः तन्त्रीस्वराः कर्णसुखाः प्रवृत्ताः स्वपन्ति नार्यः पतिभिः सुवृत्ताः नक्तञ्चराश्चापि तथा प्रवृत्ताः विहर्तुमत्यद्भुतरौद्रवृत्ताः मत्तप्रमत्तानि समाकुलानि रथाश्वभद्रासनसङ्कुलानि वीरश्रिया चापि समाकुलानि ददर्श धीमान् सकपिः कुलानि परस्परं चाधिकमाक्षिपन्ति भुजांश्च पीनानधिविक्षिपन्ति मत्तप्रलापानधिविक्षिपन्ति मत्तानि चान्योन्यमधिक्षिपन्ति रक्षांसि वक्षांसि च विक्षिपन्ति गात्राणि कान्तासु च विक्षिपन्ति रूपाणि चित्राणि च विक्षिपन्ति दृढानि चापानि च विक्षिपन्ति ददर्श कान्ताश्च समालभन्त्यः तथा परास्तत्र पुनः स्वपन्त्यः सुरूपवक्त्राश्च तथा हसन्त्यः क्रुद्धाः पराश्चापि विनिश्वसन्त्यः महागजैश्चापि तथा नदद्भिः सुपूजितैश्चापि तथा सुसद्भिः रराजवीरैश्च विनिश्वसद्भिः प्रदाभुजङ्गैरिव निश्वसद्भिः बुद्धिप्रदानान् रुचिराभिधानान् संश्रद्धधानान् जगतः प्रधानान् नानाविधानान् रुचिराभिधानान् ददर्श तस्यां पुर्यातु धानान्
ननन्द दृष्ट्वा स च तान् सुरूपान् नानागुणानात्मगुणानुरूपान् विद्योतमानान् स च तान् सुरूपान् ददर्श कांश्चिच्च पुनर्विरूपान् ततो वरार्हाः सुविशुद्धभावाः तेषां स्त्रियस्तत्र महानुभावाः प्रियेषु पानेषु च सक्तभावाः ददर्श तारा इव सुस्वभावाः स्त्रियो ज्वलन्तीस्त्रपयोपगूढाः निशीथकाले रमणोपगूढाः ददर्श काश्चित् प्रमदोपगूढाः यथा विहङ्गा विहगोपगूढाः अन्याः पुनर्हर्म्यतलोपविष्टाः तत्र प्रियाङ्केषु सुखोपविष्टाः भर्तुः पराधर्मपरानिविष्टा ददर्श धीमान् मदनोपविष्टाः अप्रावृताः काञ्चनराजिवर्णाः काश्चित् परार्ध्यास्तपनीयवर्णाः पुनश्च काश्चिच्छललक्ष्मवर्णाः कान्तप्रहीणा रुचिराङ्गवर्णाः ततः प्रियान् प्राप्य मनोभिरामाः सुप्रीतियुक्ता सुमनोभिरामाः गृहेषु हृष्टाः परमाभिरामाः हरिप्रवीरः स ददर्श रामाः चन्द्रप्रकाशाश्च हि वक्त्रमालाः वक्त्राः सुपक्ष्माश्च सुनेत्रमालाः विभूषणानां च ददर्श मालाः शतह्रदानामिव चारुमालाः न त्वेव सीतां परमाभिजातां पतिस्थिते राजकुले प्रजातां लतां प्रफुल्लामिव साधुजातां ददर्श तन्वीं मनसाभिजातां सनातने वर्त्मनि सन्निविष्टां रामे क्षणीं तां मदनाभिविष्टां भर्तुर्मनः श्रीमदनुप्रविष्टां स्त्रीभ्यः पराभ्यश्च सदा विशिष्टाम् उष्णादितां सानुसृतास्रकण्ठीं पुरावरार्होत्तमनिष्ठकण्ठीं सुजातपक्ष्मामभिरक्तकण्ठीं वने प्रनृत्तामिव नीलकण्ठीम् अव्यक्तरेखामिव चन्द्ररेखां पांसु प्रदिग्धामिव हेमरेखां क्षतप्ररूढामिव वर्णरेखां वायुप्रभुग्नामिव मेघरेखां सीतामपश्यन्मनुजेश्वरस्य रामस्य पत्नीं वदतां वरस्य बभूव दुःखोपहतश्चिरस्य प्लवङ्गमो मन्द इवाचिरस्य। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे पञ्चमः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।